శ్రీ గురుభ్యో నమః, శ్రీ మాత్రే నమః. శ్రీ అంబా భుజంగ పంచరత్న స్తోత్రం. వధూరోజ గోత్రోధరాగ్రే చరంతం లుఠంతం ప్లవంతం నటం తపతతం తం పదం తే భజంతం మనోమర్కటంతం కటాక్షాళిపాసైషు బద్ధం కురు త్వం. గజాస్య षडास्यो यथा ते तथाहं कुतो मां न पश्यस्यहो किं ब्रवीमि। सदा नेत्रयुग्मस्य ते कार्यमस्ति तृतीयेन नेत्रेण वा पश्य मां त्वम्। त्वयीत्थं कृतं चेत्तव स्वान्तमम्ब प्रसीतं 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 किमासीत्। इतोऽन्यत् किमास्ते यशस्ते कुतस्यात्ममेदं मतं चापि सत्यं ब्रवीमि। इयत्तीनमुक्त्वापि तेन्नर्तसीतं ततः शीतलात्रे मृषा जन्म ते भूत्। कियन्तं समालम्बकालं वृथास्मि प्रपश्यामि ते च स्वरूपं कदाहम्। जगत्सर्वसर्गस्थितित्वं सहेतुस्त्वमेवासि सत्यं त्वमेवासि नित्यं। त्वदन्येषु देव्येष्य नित्यत्वमुक्तं त्वदङ्घ्रित्वया सक्तचित्तोऽहमम्बा। इति श्रीमत्कामाचार्यरचित अम्बा भुजङ्गस्तोत्र पञ्चरत्नम्।